तन्नो मित्रः शं वरुणः तन्नो भवत्वर्यमा शं न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शिक्षां यास्यामः वर्णस्वरः मात्रापरं सामसन्तानः इत्युक्तः शिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अतातः सगुंहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् कामः सगुंहिता इत्याचक्षते अथाधिलोकम् पूर्वरूपम् जौरुत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यधिलोकम् अथादिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यध्युदाक्षम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनम् सन्धानम् इत्यधिविद्यम् अथादिप्रजम् अवतापूर्वरूपम् इदोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यभिप्रजम् अथाध्यात्मम् अधराहणुः पूर्वरूपम् उत्तराहणुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यधिध्यात्मम् इतीमामः सगुंहिताः य एवमेता महासगुंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसे. Why is he called? Why is he called? What do you want? What? What? Yeah, bro. I'll call you after. Yeah. Go ahead. ब्रह्मणः कोशोऽसि वेदया विहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः वासागुंसि मम गावश्च अन्नभाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने स्वाहा श्रेयान्वस्य सोसानि स्वाहा तन्त्वा भगप्रविशा स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे विभगाहन्त्वयि स्वाहा यथापप्रवदायन्ते यथा मासाहर्जनम् एवं मां ब्रह्मचारिणः भातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमाबद्ध्यः स्वा भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्वैतां चतुर्थीं महाजनस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अंगान्यन्या देवताः भुव इत्यन्तरिक्षम् सुवरिति रसो लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वा वृक्षा भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एता चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः
तायो वेद स वेद ब्रह्मा सर्वेऽस्मै देवा बलिमा वहन्ति स य एषोऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्भते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यपोह्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठते भुव इति वायौ सुवरित्यादित्ये मह इति चन्द्रहि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्मा सत्यात्मः प्राणारामम् मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षम् ज्योतिषो वान्तरदिशा अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रम् मनोवाक्त्वग् कर्ममागुम् सग्गस्नावास्ति मध्या एतदिति विधाय ऋषिरवोचत् पाङ्कम् वा इदभूम् सर्वम् पान्तेनैव पान्तग्धुस्पृणोतीति महमिति ब्रह्म ओमितेरघुम् सर्वम् ओमित्येतदनिकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ते ओमिति सामानि गायन्ते ओगुं सोमिति शस्त्राणि शगुंसन्ते ओमित्यध्वर्युः प्रतिगरम् प्रतिगृणाति ओमिति ब्रह्मा प्रसूते ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतञ्च प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रवचने च प्रथमश्च स्वाध्याय प्रवचने च प्रणरश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारादीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचन एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि अहम् वृक्षस्य रेरिव कीर्तिः पृष्ठम् गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुम् समर्चसम् सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोचार्योऽर्योऽन्ते वासिनमनुषास्ति सत्यम् वद धर्मम् चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियम् धनमाहृत्य प्रजागन्तम् माप्यवच्छेत्सि सत्यान्न प्रमदितव्यम् पुरान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् मातृपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवध्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि यानि शास्त्रश्रेयागुंसो ब्राह्मणा त्वेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् धिया देयम् संविदा देयम् अभयदिते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः संवर्षिणः युक्ताः अलोकधर्मकाः स्युः यथा ते तेऽत्र वृत्तेरन् तदा तत्र वर्तेताः तेषु तेषां ब्राह्मणाः संवर्षिणः युक्ताः अलोकधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एषा देशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुपैतदुपास्यम् शन्नो मित्रः शं वरुणः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः
नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवदादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावेत् तद्वक्तारमावेत् आवीन्माम् आवेत् वक्तारम् ॐ शान्ति शान्ति शान्तिः. And then if you want to look up Niraktam once. श्रीयकान्ताय कल्याणधये श्रीराम श्रीवेङ्कटनिवासाय श्रीवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्. इन्दिरारमण गोविन्द गोविन्द. Yeah, it's a possible. Oh, in the cabinet to the right of the microwave, there should be that colander. We'll do this, then dum dum, and then so we'll do that one twice. In a second. Ordering it right now. You can just dip it in that water so it becomes gum water.
Is it almost done? Done towel working. Mangalam Gosalemdraya Mahaniya Gunahatmane Chakravarti Dhanojaya Sarvabhaumaya Mangalam Veda Vedanta Vedyaya Meghashyamavati Murtaya Muntan Mohanarupaya Punyashlokaya Mangalam Govinda Govinda. Okay, you got a fresh Karpuram ready? And do we have any other fruits? Fruits I think. But దాంట్లో అక్కడ ఆల్మండ్స్ ఉంటాయి కదా ఆ బాక్స్లో అయిపోతాం. Can you put water in this? More coffee? Yeah. Guys, so you can stop that. Ajam Bhagavan Shrimadakilamhe Mandhala Mandhanadharanethra Mandhala Kanthalasya Nikila Sura Surabandita Varahakshetra Vibhoshanasya Sejadala Garudadala Simhadala Prabhadala Narayana Anjana Disikarivala Kulasya Nadhamuka Bodhani Dividi Gunasavarana Satvanidhi Tatvanidhi Bhakti Gunapurna Sri Zaila Purna Gunavamshavada Parama Purusha Kripapura Vibhramada Tunga Shrunga Galadhyagana Ganga Samalingitasya Kanishajan Samalingitasya Sematika Gunaramanuja Namankita Bhuma Shayasuradhama Layavanarama Yatavanasima Parivrita Vishankataranam Tarabisham Hitabhaktira Sanidjaranantarya Harya Prashavanadhara Pura Vibhramata Salila Bharabharita Mahatatakamanitasya Kaligattama Valamartana Kalidodhyama Vilasadhyamaniamadi Mamunikarani Sevyamana Pratyakshi Bhavannija Salila Samadhyana Madhyanikila Papanashana Papanashana Tirtha Dhyasitasya Murari Sevakadaradi Pidata Nirarthi Devana Rasa Bhusara Varadi Sundhara Suranghanardi Karanga Saushtava Kumaratakriti Kumaratharaka Samapanodaya Tanuna Padaka Mahapadamaya Vihapanodita Sakala Bhukana Vidita Kumaradhara Vidana Tirtha Vichitasya Dharani Dala Katasa Kala Hatakadira Shabasarira Katapahula Vividamala Hadika Durajara Vilokana Matra Vidata Vivita Mahapadaka Swami Pushkarani Sanetasya Bahusangada Narakavada Padukka Galigangada Galashodpata Janapataka Vinipataka Rujinada Galasarta Kamalar Shubamajana Dana Sajana Barita Nijaturita Hadini Janasatarir Gadabepi Yamana Salila Sambrata Vishankada Tirtha Vibhushatasya Eva Madhima Bhuri Manjima Sarvapada Garvahapaka Sindhudambara Harishambara Vivida Vipula Punya Tirtha Hanivahasya Shri Mato Venkadachalasya Shikari Shekhara Mahakalpa Shakhi Nityotsava Pakshottsava Masotsava Sambatsarotsavadi Vividotsava Kratananda Srimadanandarayavasaha Shri Shri Padmavati Nayika Sameta Shri Varadarajaswaminaha Supritaha Suprasannaha Varada Bhavandviti Mahamto Nena Anubhrannanto Tadhastu Swaminaha Devijayi Bhavom. Let's give me the heart of that part. Arudafpal Shankadhara Chakradhara Sahasradhara Purusha Sukta Bhattar Mangalavadhyam. Hit the lights. Om Shriyakandaya Kalyana Dayar Shinam Ganta
श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिभ्रमालोकशुभ्रविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामाद्रमणिमार्दवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाचार्यपरोहमे सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम् विरारमण गोविन्द पाल शंखधार चक्रधार सहस्रधार मत्थर मंगलावाद्यम की नीट गट्टी मैडम grab one of those buckets, put them up here. This might not have enough space. It'll be okay. We'll only do it twice, so we can empty that. Right? Here, you want to do it? Yeah. हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभोमिं विश्वतो विश्वा अत्यतिष्ठद्दशां गुणम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्यैकानः यथन्नेनाधिरोहति एतावानस्य महिमा अधोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वोदये पूरुषः पादोऽस्येह भवात् पुनः सर्वं श्रीकृष्णार्पणमस्तु We can stop the live stream.